श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि प्रणतसुरकिरीटप्रान्तमन्दारमाला विगलितमकरन्दस्निग्धपादारविन्दः पशुपतिविधिपूज्यः पद्मपत्रायताक्षः फणिपतिपुरनाथः पातु मां देवनाथः प्रणतसुरकिरीटप्रान्तमन्दारमाला विगलितमकरन्दस्निग्धपादारविन्दः पशुपतिविधिपूज्यः पद्मपत्रायताक्षः फणिपतिपुरनाथः पातु मां देवनाथः देवाधिनाथकमलाप्रतनेशपूर्वां दीप्तान्तरां वकुलभूषणनाथमुख्यैः रामानुजप्रभृतिभिः परिभूषिताग्रां गोप्त्रीं जगन्ति कुरुपङ्क्तिमहं प्रपद्ये दिव्ये दयाजलनिधौ दिविषन्नियन्तुः तीर्थं निदर्शितपदस्तु जगन्निषेव्यं प्राचः कवीन् निगमसंवितसूनुतोक्तीन् प्राचेतसः प्रभृतिकान् प्रणयाम्यभीक्ष्णम् मातस्त्वमम्बुरुहवासिनि किञ्चिदेतति विज्ञाप्यते मयि कुरुष्व तथा प्रसादम् आकर्णयिष्यति यथा विबुधेश्वरस्ते प्रयानसौ पृथुकजल्पितवन्मदुक्तिं निर्विश्यमानविभवं निगमोत्तमाङ्गैः स्तोतुं क्षमं मम च देवपते भवन्तं गावः पिबन्तु गणशः कलशाम्बुराशिं किन्तेन तर्णकगणास्तृणमाददानाः अज्ञातसीमकमनन्तगरुत्मदाद्यैः तं त्वां समाधिनेतैरपि सापि दृष्टं तुष्टूषतो मम मनोरथसिद्धिदायि दासेषु सत्य इति धारय नामधेयम् विश्राणयन्मम विशेषविदाम् अनिन्द्याम् अन्तर्वतीं गिरमहेन्द्रपुराधिराज स्तव्यस्तवप्रिय इतीव तपोधनोक्तम् स्तोतेति च त्वदभिधानम् अवन्ध्ययत्वम् संरक्षणीयममराधिपते त्वयैव दूरं प्रयातमपि द्युत्यजगाढबन्धम् आकृष्टवानसि भवान् अनुकम्पमानः सूत्रानुबद्धशकुनिक्रमतः स्वयं मां व्यामोहिता विविधभोगमरीचिकाभिः विश्रान्तिमद्य लभते विबुधैकनाथ गम्भीरपूर्णमधुरं मम धीर्भवन्तं ग्रीष्मे तटाकमिव शीतमनुप्रविष्टा दिव्ये पदे जलनिधौ निगमोत्तमाङ्गे स्वान्ते सतां सवितृमण्डलमध्यभागे ब्रह्माचले च बहुमानपदे मुनीनां व्यक्तिं तवत्र दशनाथ वदन्ति नित्यां तीर्थैर्वृतं व्रजनदुर्गतिनाशनार्हैः शेषक्षमाविहगराजविरिञ्चिमुजुष्टैः नाथ त्वया नतजनस्य भवौषधेन प्रख्यातमौषधगिरिं प्रणमन्ति देवाः स्वाधीन विश्वविभवन् भगवन् विशेषात् त्वां देवनायकमुशन्ति परावरज्ञाः प्रायः प्रदर्शयितुमेतदिति प्रतीमः त्वद्भक्तिभूषितधियाम् इह देवभावम् तत्त्वानि यानि चिदचित्प्रविभागवन्ति त्रय्यन्तवृद्धगणितानि सितासितानि दीव्यन्ति तान्यहि पुरन्दरधामनाथ दिव्यास्त्रभूषणतया तव विग्रहेऽस्मिन् भूषायुधैरधिगतं निजकान्तिहेतोः भुक्तं प्रियाभिरनिमेषविलोचनाभिः प्रत्यङ्गपूर्णसुषमा सुभगं वपुस्ते दृष्ट्वा दिशौ विबुधनाथ न तृप्यतो मे वेदेषु निर्जरपते निखिलेष्वधीतं व्यासादिभिर्बहुमतं तव सूक्तमग्र्यम् अङ्गान्यमूनि भवतः सुभगान्यधीते विश्वं विभो जनितवन्ति विरिञ्च पूर्वं देवेश्वरत्वमिह दर्शयितुं क्षमस्ते नाथ त्वयापि शिरसा विधृतः किरीटः एकीकृतद्युमणिबिम्बसहस्रदीप्तिः निर्मूलयन्मनसि मे निबिडं तमिस्रम् मुग्धस्मितामृतशुभेन मुखेन्दुना ते
संगम्य संसरण संज्वर शान्तयेन संपद्यते विबुधनाथ समाधियोग्य शर्वर्यसौ कुटिलकुन्तल कान्तिरूपा बिम्बाधरं विगज पंकजलोचनन्ते लम्बालकं ललितकुण्डलदर्शनीयं कान्तं मुखं कनककैतककर्णपूरं स्वान्तं विभूषयति देवपते मदीयं लब्धातिथौ क्वचिदियं रजनीकरेण लक्ष्मी स्थिरासुरपते भवतो ललाटे यत्स्वेदबिन्दुकणिकोद्गत बुद्बुदान्तः रक्षः पुरास पुरुषो जनिशूलपाणिः लावण्यवर्षिणि ललाटतलेघनाभे बिभ्रत्तनिर्गुणविशेषमिवोर्ध्वपुण्ड्रं विश्वस्य निर्जरपते तमसावृतस्य मन्ये विभावयसि माङ्गलिकप्रदीपम् आहुश्रुतिं विबुधनायक तावकीनाम् आशागणप्रसवहेतुमधीतवेदाः आगन्निते तदीयमार्तरवे प्रजानाम् आशाः प्रसादयितुमादिशति स्वयं त्वाम् कन्दर्पलाञ्छन तदुत्कृतशैकनाथ कान्तिप्रवाहरुचिरे तव कर्णपाशे पुष्यत्यसौ पृथिमुखस्थितिदर्शनीया भूषामयी मकरिका विविधान् विहारान् नेतं सरोजवसतिर्निजमाधिराज्यं नित्यं निशामयति देवपते भ्रुवौ ते एवन्न चेदखिलजन्तुविमोहनार्हा किं मातृका भवति कामशरासरस्य आलक्ष्य सत्त्वमतिवेलदयोत्तरङ्गम् अभ्यर्थिनामभिमतप्रतिपादनार्हम् स्निग्धायतं प्रथिमशालि सुपर्वनाथ दुग्धाम्बुधेरनुकरोति विलोचनन्ते विश्वाभिरक्षणविहारकृतक्षणैस्ते वैमानिकाधिपविडम्बितमुग्धपद्मैः आमोदबाहिभिरनामयवाक्यगर्भैः आर्द्रीभवाम्यमृतवर्षनिभैरपाङ्गैः नित्योदितैर्निगमनिश्वसितैस्तवैषा नासानभश्चरवते नयनाब्धिसेतुः आम्रेडितप्रियतमा मुखपद्मगन्धैः आश्वासिनी भवति सम्प्रति मुह्यतो मे आरुण्यपल्लवितयौवनपारिजातम् आभीरयोषितनुभूतमवर्त्यनाथ वंशेन शङ्खपतिना च निषेविदन्ते बिम्बाधरं स्पृशति राघवती मतिर्मे पद्मालयावलय दत्त सुजातरेखे त्वत्कान्तिमे चकित शङ्खनिभे मतिर्मे विस्मेरभावरुचिरा वनमालिकेव कण्ठे गुणी भवति देवपते त्वदीये आजानुलम्बिभिरलङ्कृतहेतिजालैः जाघातराजिरुचिरैर्जितपारिजातैः चित्राङ्गदैस्तदशपुङ्गवजातसङ्गा त्वद्बाहुभिर्मम दृढं परिरभ्यते धीः नीलाचलोदितनिशाकरभास्कराभे शान्ताहिते सुरपते तव शङ्खचक्रे पाणेरमुष्य भजदामभयप्रदस्य प्रत्यायनं जगति भावयतः स्वभूम्ना अक्षोभणीयकरुणाम्बुधि विद्रुमाभं भक्तानुरञ्जनममर्त्यपते त्वदीयं नित्यापराधचकिते हृदये मदीये दत्ताभयं स्मरति दक्षिणपाणिपद्मं दुर्दान्तदैत्यविशिगक्षतपत्रभङ्गं वीरस्य ते विबुधनायक बाहुमध्यं श्रीवत्सकौस्तुभरमावनमालिकाङ्गं चिन्तानुभूय लभते चरितार्थताम्नः वर्णक्रमेण विबुधेश विचित्रिताङ्गी स्मेरप्रसूनसुभगा वनमालिकेयं हृद्या सुगन्धिरजगत्कमलामणीन्द्र नित्या तव स्फुरति मूर्तिरिव द्वितीया आर्द्रं तमोमथनमाश्रिततारकन्ते शुद्धं मनस्सु मनसामृतं दुहारं तत्तादृशं विबुधनाथ समृद्धकामं सर्गेष्विदं भवति चन्द्रमसां प्रसूतिः विश्वं निगीर्य विबुधेश्वर जातकार्श्यं
मध्यं वलित्रय विभाव्य जगद्विभागम् आमोदिनाभिनलिनस्थ विरिञ्च भृङ्गम् आकल्पयत्युदरबन्ध इवाशयो मे नाकौकसां प्रथमतामधिकुर्वते ते नाभि सरोजरजसां परिणामभेदाः आराधयद्भिर्हतैर्भवतः समीची वीरोचिता विबुधनायक इत्यभिख्या पीताम्बरेण परिवारवती सुजाता दास्ये निवेशयति देवपते दृशौ मे विन्यस्तसव्यकरसङ्गमजायमान रोमाञ्चरम्यकिरणा त्वदीया स्त्रीरत्नकारणमुपात्त तृतीयवर्णम् दैत्येन्द्रवीरशयनं दयितोपधानम् देवेश यौवन गजेन्द्रकराभिरामम् पुरीकरोति भवदूर्युगं मनो मे लावण्यपूरललितोर्धपरिभ्रमाभम् लक्ष्मीविहारमणिदर्पणबद्धसख्यम् उपाङ्गणेषु कृतचङ्क्रमणं तवैतते जानोद्वयं सुरपते न जहाति चित्तम् दूत्ये दुकूलहरणे व्रजसुन्दरीणाम् दैत्यानुधावनविधावुपिलब्धसाह्यम् कन्दर्पकाहळनिषङ्गकलाचिकाभम् जङ्घायुगं जयति देवपते त्वदीयम् पाषाणनिर्मिततपोधनधर्मदारम् भस्मन्युपाहित नरेन्द्रकुमारभावम् सम्बाहितं त्रिदशनाथरमामहेभ्याम् सामान्यदैवतमुशन्ति पदं त्वदीयम् आवर्जिताभिरनुषज्य निशां सुजालैः देवेश दिव्यपदपद्मदलायिताभिः अन्याभिलाषपरिलोलमिदं मदीयम् अङ्गीकृतं हृदयमङ्गुलिभिः स्वयन्ते पङ्कान्यसौ मम निहन्ति महस्तरङ्गैः गङ्गाधिकां विदधति गरुडश्रवन्तीं नाकौकसां मणिकिरीटगणैरुपास्य नाथत्वदीयपदयोर्नगरत्रपङ्क्तिः वज्रध्वजाङ्कुशसुधाकलशातपत्र कल्पद्रुमाम्बुरुहतोरणशङ्खचक्रैः मत्स्यादिभिश्च विबुधेश्वरमण्डितन्ते मान्यं पदं भवतु मौलिविभूषणं नः चित्रं त्वदीयपदपद्मपरागयोगात् योगं विनापि युगपद्विलयं प्रयान्ति विश्वञ्च निर्जरपदे शिरसि प्रजानां वेधस्वहस्तलिखितानि दुरक्षराणि ये जन्मकोटिभिरुपार्जितशुद्धधर्माः तेषां भवच्चरण भक्तिरतीव भोग्या त्वज्जीवितैस्त्रिदशनायक दुर्लभैस्तैः आत्मानमप्यकथयः स्वयमात्मवन्तम् निष्किञ्चनत्वधनिना विबुधेशयेन न्यस्तस्वरक्षणभरस्तव पादपद्मे नानाविधप्रथितयोगविशेषधन्याः नार्हन्ति यस्य शतकोटितमां सकक्ष्याम् आत्मापहाररसिकेन मयैव दत्तम् अन्यैरधार्यमधुना विबुधैकनाथ स्वीकृत्य धारयितुमर्हसि मां त्वदीयम् चोरोपनीतनिजनूपुरवत्स्वपादे अज्ञानवारिधिमपाय दुरन्धरं माम् आज्ञाविभञ्जनमकिञ्चन सार्वभौमम् विन्दन् भवान् विबुधनाथ समस्तवेदी किन्नाम पात्रमपरं मनुते कृपायाः प्रह्लाद गोकुल गजेन्द्र परीक्षिताद्याः त्रातास्त्वया ननु विपत्तिषु तादृशीषु सर्वं तदेकमपरं मम रक्षणन्ते सन्तोल्यतां त्रिदशनायक किङ्गरीयः वात्याशतेर्विषयरागतया विवृत्तैः व्याघूर्णमानमनसं विबुधाधिराज नित्योपतप्त इति मां निजकर्मघर्मैः निर्वेशयस्वपदपद्म मधुप्रवाहम् जय विबुधपदे त्वं दर्शिताभीष्टदानः सहसर्जवासा मेदिनीभ्यां वशाभ्यां नलवनमिव मृद्गन् पापराशिं नतानां गरुडसरिदनूपे गन्धहस्तीव दिव्यन् जय विबुधपदे त्वं दर्शिताभीष्टदानः सहसर्जवासा मेदिनीभ्यां वशाभ्यां
నలవనమివ మృద్గన్ పాపరాశిం నతానాం గరుడసరిజనూపే గంధహస్తీవ దివ్యన్ నిరవధి గుణజాతం నిత్య నిర్దోషమాద్యం నరకమథనదక్షం నాకినాం ఏకనాథం వినత విషయ సత్యం వెంకటేశ కవిస్వాం స్తుతిపదమధిగచ్చన్ శోభతే సత్యవాది నిరవధి గుణజాతం నిత్య నిర్దోషమాద్యం నరకమథనదక్షం నాకినాం ఏకనాథం వినత విషయ సత్యం వెంకటేశ కవిస్వాం స్తుతిపదమధిగచ్చన్ శోభతే సత్యవాది కవితార్కిక సింహాయ కళ్యాణ గుణశాలినే శ్రీమతే వెంకటేశాయ వేదాంత గురవే నమః. ఇది కవితార్కిక సింహ సర్వతంత్ర స్వతంత్ర వేదాంతాచార్య కృతిషు దేవనాయక పంచాశత్ సమాప్తా.